जरा ठहरो, बस यही रुक जाओ, क्योंकि आज जो आवाज़ तुम्हारे कानों में पड़ने वाली है वो हर किसी के नसीब में नहीं होती। अगर ये वीडियो तुम्हारी स्क्रीन पर आया है तो समझ लो कि तुम्हारे जीवन का दरिद्रता काल समाप्त हो चुका है और दैविक धन चक्र जागृत हो गया है। आज तुम वो सुनोगे जो साधारण नहीं बल्कि साक्षात ब्रह्मांडीय शक्ति है। माता लक्ष्मी की कृपा, महाराज कुबेर का खजाना और भगवान विष्णु का सुदर्शन चक्र, ये तीनों एक साथ तुम्हारे भाग्य के बंद दरवाजों पर दस्तक दे रहे हैं। ये कोई मामूली मंत्र नहीं है, ये एक ऐसी चाबी है जो 7 जन्मों की गरीबी को भी भस्म करने की शक्ति रखती है। इसे सुनने मात्र से ही आपके जीवन की समस्याएं ऐसे पिघलने लगेंगी जैसे सूरज के सामने बर्फ। जिस पर इन तीनों महाशक्तियों का हाथ हो, उसे सफल होने से पूरी कायनात भी नहीं रोक सकती। लेकिन याद रखना, ब्रह्मांड आधे अधूरे मन वालों को कुछ नहीं देता। अगर आज तुमने इस मंत्र को बीच में छोड़ा तो तुम उस दैविक अवसर को खो दोगे जो शायद सालों की तपस्या के बाद तुम्हें मिला है। इसलिए अपनी आत्मा को जागृत करो, मन को एकाग्र करो और पूरे 108 बार इस चमत्कारिक ध्वनि में खुद को डुबो दो। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना। धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः। ॐ पूर्णत्वं जगति समृद्धि आगच्छतु। ॐ शक्तिः चेतना धनवर्धिनी। ॐ ऐश्वर्यं भूतिः वसुधा प्रवहति। ॐ श्रीं ह्रीं क्लीं धनदात्री नमः।